क्षयाय जिन्वथ आपो जनयथा जनः श्रीमन्महागणाधिपतये नमः गौरे देवताभ्यो नमः शुद्धोदस्नानं समर्पयामि स्नानानन्तरं शुद्धाचमनीयं समर्पयामि वस्त्रैक्मं समर्पयामि तदा भावे अक्षतान् समर्पयामि अधिपतये नमः वस्त्रैक्मं समर्पयामि तदा भावे अक्षतान् समर्पयामि यज्ञोपवेदं परमं पवित्रमारां दुरादर्शां नित्यपुष्टां करीषिणीं ईश्वरीं सर्वभूतानां तामिगोपये श्रियं श्रीमन्महागणाधिपतये नमः गन्धान् धारयामि आयने ते परायणे दूर्वारोहन्तु पुष्पिने सदास्य पुण्डरीकान् समुद्रस्य गृहायिने लंबोदराय नमः विकटाय नमः विकटराजाय नमः धूम्रकेतवे नमः गणाध्यक्षाय नमः बालचन्द्राय नमः वक्रतुण्डाय नमः शूर्पकर्णाय नमः हेरम्बाय नमः स्कन्दपूर्वजाय नमः श्रीमन्महागणाधिपतये नमः सुमुखच्छेकदन्तश्चक्रबिलो गजकर्णिकलम्बोदरश्च विकटो विघ्नराजो गणाधिप धूमकेतुर्गणाध्यक्षपालचन्द्रो गजाननः वक्रतुण्डशूर्पकर्णो हेरम्बस्कन्दपूर्वजा षोडशैतानि नामानि यः पठेत् शृणुयालभे विद्यारम्भे विवाहे च प्रवेशे निर्गमे तदा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते श्रीमन्महागणाधिपतये नमः पुष्पाणिं समर्पयामि।